योग शास्त्रे जत वक्तव्यम तो पूर्व वक्तृभि श्रुतम भवद्भिः सांख्य योगौ इमे द्वे दर्शने प्रसिद्ध है। उभयो प्रायः समत्वम दृश्यते किंतु अस्य विशेषः योगे सांख्या। सांख्य ईश्वरम नांगीकरोति, योगश्च ईश्वरम अंगीकरोति। अतः ईश्वर प्रणिधानाद् वा इति सूत्रात् प्रारभ्यते। अतः भूमिका रूपेण किंचित उच्यते। योगः ईश्वरं स्वीकरोति, सांख्यः न स्वीकरोति। एतद् वैषम्यम् अस्ति। ईश्वरः किमर्थं योगः अंगीकरोति, सांख्यं च कथं नांगीकरोति इति विवेचनीयं भवति। यथा यदा योगेपि कर्तृ प्रकृति प्रधानम कर्तृ, सांख्येपि प्रधानम कर्तृ। पुरुषस्तु उभयत्र समः, चिन्मात्र रूपः केवलः विज्ञान रूपः, सच्चिद चिद रूपः न तु आनंद रूपः। आनंद रूपः सांख्ये योगे च पुरुषो नास्ति। केवलम वेदांत मते अद्वैत वेदांत मते बाद्वैत वेदांत मते आनंद रूपः आत्मा भवति। अन्यत्र क्वचिदपि आनंद रूपः आत्मा नास्ति, आनंदवान अस्ति। सांख्य मते योग मते च आनंद सुख विशेषः सुखम वा न पुरुषस्य धर्म अपितु यत्र सत्वम तत्र आनंदः। सत्वम रजस तमः इति प्रधान है प्रकृतौ, तत्रैव सुखम विषयेषु सुखम किंतु पुरुषे सुखम नास्ति। तर्हि कैवल्ये पुरुषे सुखम भवति न वा भवति सांख्य योगयोर मते। स्वरूपावस्थिति केवलस्य भावः कैवल्यम, स्वरूपावस्थानं चिन्ह मात्रं पुरुषस्य स्वरूपं यदा भवति तदा पुरुषः केवल इत्युच्यते। न च तत्र सुखम सुखम नानुभवति। वेदांत मते च सुख स्वरूप आनंद स्वरूप पुरुषः इति अस्ति वेदांत मते और सांख्य मते च। वेदांते च पुरुषः एकः, सांख्ये च पुरुष बहुत्वं सिद्धम तथैव योगेति यत् सांख्ये तद्योगे। तत्र विषय बहु न वक्तव्यम भविष्यति यतः सांख्य कारिका तो भवद्भिः अधीता एव। योग शास्त्रम अधीतम वा नाधीतम वा किंतु सांख्य कारिका प्राय सर्वैरेव पुरुष बहुत्वं सिद्धम। तर्हि ईश्वरः ईश्वरं सांख्यः कथं नांगीकरोति यतः ईश्वरः किमर्थम् अंगीक्रियता किं जगत रचनार्थम। यदि ईश्वरं विना जगत रचना अनुपद्येत तर्हि ईश्वरः अंगीकर्तव्यः। जगत रचनायाम ईश्वरस्य किंचित साहाय्यं बुद्धि योगो वा नास्ति। कुतः चेतनम अनाश्रित्यापि चेतनम विनापि प्रधानम प्रकृति प्रधीयते सत्वरजस तमान शिवा सर्वाणि प्रपंच सर्वं प्रपंच जातम वा अस्मिनिति प्रधानम। प्रधानम नाम प्रकृति सत्वरजस तमसाम साम्यावस्था। यदा गुण वैषम्यम जायते तदा सृष्टि यदा च गुणानां साम्यम तदा प्रधानम इत्यभिधीयते। तर्हि स्वतः एव प्रधाना स्वतंत्रा प्रकृति स्वयमेव जगत रचनां करोति। किमर्थं जगत रचनां करोति पुरुषस्य भोगार्थम अपवर्गार्थम च। तर्हि ईश्वरस्य का आवश्यकता। अचेतनापि चेतनावदिवलिंगम भाति यथा क्षीरस्य यथा अज्ञस्य प्रवृत्तिर्वत्स विबुद्धि निमित्तं भवति तथा अज्ञस्यापि जड़स्यापि प्रधानस्य वत्स कल्पस्य पुरुषस्य भोगार्थम अपवर्गार्थम च प्रवृत्ति भवति। तर्हि किम ईश्वरेण पुरुषः भोक्ता भोक्ता अभोगदात्री च प्रकृति। प्रकृति कथम भोगम ददाति
इंद्रियार्थेभ्य इंद्रियैः विषयान् गृहीत्वा शब्दादीन् विषयान् इंद्रियैः गृहीत्वा इंद्रियाणि मनसा सह बुद्धै अर्पयन्ति इंद्रियाणि बुद्धिश्च तत्तद् भोगाकाराकारिता भवति। सुखाकारा भोगो नाम सुख दुखान्तर साक्षात्कार। सुखाकाराकारिता दुखाकाराकारिता च बुद्धिर्भवति। बुद्धौ च शुद्धस्य विशुद्धस्य अभिजात मणिकल्पस्यैव अभिजात स्वच्छ मणिकल्पस्य पुरुषस्य प्रतिबिंबो जायते। कुत्र शुद्धायां बुद्धौ भोगाकारायां बुद्धौ अपवर्गाकारायां च बुद्धौ पुरुषस्य प्रतिबिंबो जायते। बिंब प्रतिबिंबयोः अभेद इति अंगीक्रियते। भेद पक्षे थी पुरुष स्वप्रतिबिंबं बुद्धौ दृष्ट्वा विवेकम तु नास्ति। विवेक ख्याति ख्याति ज्ञानम तदा नास्ति। स्वाधीनम एव स्वप्रतिबिंबं मनो बुद्धि बुद्धौ प्रतिबिंब पुरुष प्रतिबिंब यदा सुखाकाराकारितायां बुद्धौ बिंबितो भवति तदा सुखी भवति। दुःखाकाराकारितायां बुद्धौ यदा बिंबितो भवति तदा दुःखी भवति। यथा आकाशस्थस्य चंद्रस्य प्रतिबिंबः जले गच्छति तो उपाधि धर्मम अनुवर्तते। जले चलायमाने सति चलतीव ह्रसतीव तथैव पुरुषः बिंबगतान् सुखादीन् अविवेका अविद्यावसात्मनि अध्यारोप्य सुखी जायते दुखी जायते। यदा च विवेक ख्यातिर्भवति तदा मुच्यते। तर्हि कस्य बन्धः कस्य मोक्षः? पुरुषस्य नास्ति बन्धः न च पुरुषस्य मोक्षः अपितु बुद्धेर्मोक्षः बुद्धेर्बन्धः। रूपैः सप्तभिरेव प्रकृतिं बध्नात्यात्मानं रूपैः सप्तभिरेव बध्नात्यात्मानं आत्मना प्रकृति। ज्ञान वैराग्य ऐश्वर्य अनैश्वर्य धर्म अधर्म सुख ज्ञान अज्ञान ज्ञान धर्म धर्म ज्ञानम वैराग्यम और ऐश्वर्यं च एतत् चतुष्टयम् एतत् व्यतिरेक रूपम चतुष्टयम्। तर्हि ज्ञानम विहाय सप्तभि रूपै आत्मानमेव प्रकृति बध्नाति अर्थात तत्तद् विषयाकाराकारिता भवति। अजदा च स्वयमेव समतमादि योगादिभिः अथवा चतुर्विंशति तत्वानां ज्ञानेन सह यदा तत् विवेक ख्यात्याकाराकारिता बुद्धिर्भवति तदा आत्मानमेव मोचयत्। तदा पुरुषः जानाति अहमेव मुक्तः। मुक्तायां बुद्धौ सत्यां विजानाति अहमेव मुक्त इति सांख्यानां प्रक्रिया योगानां च। इदानीं प्रस्तावित ईश्वरस्य का आवश्यकता? सांख्ये ईश्वरस्य आवश्यकता नास्ति। तर्हि जगत् रचनां कः करिष्यति? प्रकृति। कुतः करिष्यति? प्राणिनां भोगार्थं। प्राणिनां भोगाः कर्मजा भवन्ति। तर्हि कर्माणि कुत्र तिष्ठन्ति? यत् कर्मानुसारेण संस्कारानुसारेण केचित् कांश्चित् पुरुषान् दुःखिनः कांश्चित् पुरुषान् सुखिनः करिष्यत् प्रकृति। कुतो विवेकः नास्ति जड़े कथं विवेकः स्यात्? किन्तु बुद्धौ बुद्धि तु प्रकृति महत्त्वं तत्रैव संस्कार रूपेण कर्माणि सर्वाणि सेरते। अतः आशय कर्माशय का बुद्धि तत्रैव बुद्धौ एव सर्वाणि कर्माणि संस्कार रूपेण तिष्ठन्ति। तत्तद् अनुसारेण स्वतः एव फलाकारेण परिणमति प्रकृति। ईश्वरस्य आवश्यकता योगे च योगे भी प्रकृतिरेव स्वतंत्रा चेतन सहाय्यं विना प्रवर्तताम्। तर्हि ईश्वरः कथम् अंगीकरोति? तर्हि व्यास भाष्यकार इदानीं वदति कि ईश्वरः अंगीकर्तव्यः। किमर्थं? न जगत् कर्ता ईश्वरः अंगीकर्तव्यः। जगत् निर्माणाय अत्र ईश्वरः नापेक्षते अपितु योग सिद्ध उपाय भूतः ईश्वरः। ईश्वर अंगीकर्तव्य जत्प्रणिधानात् योग सिद्धि।
योग साधनोपायतया ईश्वर अतरंगीकृत न तो नैयायिकवत जगत कर्ता ईश्वर अतरंगी। यदि जगत कर्ता ईश्वर न्याय मते ईश्वर यदि न स्यात् तर्हि जगत कर्तुं जात। वेदांते भी ईश्वर जगत कर्ता अंगीक्रियते, किंतु सांख्य जगत कर्त्री प्रकृति प्रधान भूता प्रकृति और ईश्वर किमर्थम अंगीक्रियते सर्व ईश्वर संपन्न क्लेश कर्म विपाका शरीर प्रामृष्ट पुरुष विशेष ईश्वर सच पुरुष विशेष है, किंतु सांख्य नांगीकृत क्वचित निषिद्धोपि न ईश्वर। यदि एवं विध सांख्येपि ईश्वर स्वीक्रियेत तरी को दोष। पुरुष विशेष ईश्वर तिष्ठतु नाम, किंतु तथा तत्र न अंगीकृत न च तत्र सांख्यम सांख्यम ज्ञानम तत्र भक्ति नोपादीयते। इदम च शास्त्रम भक्ति परम ज्ञान परमपि भक्ति परमपि ईश्वर प्रणिधानाद्वा इति सूत्रादेव प्रारंभ क्रियते। किंतु सांख्य शास्त्रे पंचविंशति तत्वज्ञ जत्र पुत्राश्रमे बसन जति मुंडी शिखी वापी मुच्यते नात्र तत्र ईश्वर से भक्ति आवश्यकता नास्ति। गुरु भक्ति क्रियता, किंतु ईश्वर भक्ति ईश्वर एव नास्ति तर्हि तस्य ईश्वर से भक्ति का अस्ति च उभयोः शास्त्रयोः। वेदांते च सांख्यस्यापि खंडनम कृतम एतेन योगः प्रत्युक्त इति सूत्रेण रचनानुपत्ते एतेन योगः प्रत्युक्त इति सूत्रेण योग शास्त्रस्यापि खंडनम कृतम। चेतना इच्छतेर्ना शब्दम रचनानुपत्ति इत्यादि अनेक सूत्रैश्च सांख्यस्य प्राधान्य न खंडनम भवतु। शास्त्रे एकम शास्त्रम अपरे शास्त्रे खंडते मंडते वा किंतेन वयम ईश्वरमेव चिंतयामः इदानीं तर्हि अत्र ईश्वरस्य प्रकृति किम एतस्मादेव आसन्नतमः समाधिर्भवति यथास्य लाभे भवति अन्योपि कश्चित् उपायो न वायते। योगश्चित्तवृत्ति निरोध इति तावत् प्रक्रान्तः। योगश्चित्तवृत्ति सर्वासां चित्तवृत्तीनां निरोधे सति संस्कार मात्रा विशेषे सति असंप्रज्ञात समाधिर्भवति। तदा यदा च द्रष्टु स्वरूपे अवस्थानं भवति तत् असंप्रज्ञात। यदा वितर्का सवितर्का सविचारा सस्मिता सानंदा इत्येवं रूपा चतुर्भेद भिन्ना भिन्न समाधिर्भवति स च समाधि संप्रज्ञात इति तावत् आचार्य विवेचितम्। वृत्तीनामपि विवेचनं कृतं पूर्वम्। इदानीं पृच्छते तर्हि समाधिरपि योगस्यापि भेदत्रयं कृतं किम्? मृदु मध्यमः मध्यः तीव्रः। मृदुरपि भेदत्रयं मृदु मृदु मध्यः तीव्रः मृदु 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 मध्यः मृदु तीव्रः एवं मध्यस्यापि मृदु मध्यः मृदु तीव्रः मृदु मध्यः मृदु इति एवं विध 9 प्रकारः योगः तावत्। तेषु 9 विधेषु अंतिमः यः तीव्र तीव्र तीव्रः स अत्यंत वेगतमः भवति अति शीघ्रमेव समाधिं योजयति। तर्हि तत्रैव प्रश्नः क्रियते चित्तवृत्ति निरोधात् अतिरिक्तोऽपि कश्चित् तीव्रतरः उपायः अस्ति वा नास्ति वा? किम् एतस्मादेव आसन्नतमः समाधिर्भवति अथा किम् चित्तवृत्ति निरोधादेव आसन्नतम निकटवर्ती भवति अतिशयन लभ्यतमः भवति समाधिर्वा अन्यः कश्चित् उपायो वर्तते न वा भवति अन्योपि कश्चित् उपायो न वा इति तदा सूत्रकारः वदति अस्ति उपायः। कः उपायः? सरलः उपायः सर्वजनसुलभः ईश्वर प्रणिधानात् वा इति। ईश्वर प्रणिधानात् ईश्वरस्य प्रणिधानम् ईश्वर प्रणिधानम प्रणि उपसर्गा धा धातु प्रणिधि इति प्रणिधानम भावे लुट प्रणिधानम नाम भक्ति विशेषा उपासना विशेषा तत्तदाकाराकारी चित्तवृत्ति विशेष ईश्वराकारी चित्तवृत्ति
ईश्वराकारी चित्तवृत्ति नाम उपासना भक्ति। ईश्वर से प्रणिधानम भक्ति विशेष इति ईश्वर प्रणिधानम तस्मात् ईश्वर प्रणिधानाद हेतु पंचमी बा इति विकल्पेन। ईश्वर प्रणिधानाद बा योगः सिद्धिर्भवति चित्तवृत्ति निरोधाद बा असंप्रज्ञात योग सिद्धिर्भवति। मुख्य असंप्रज्ञात योग तदंग भूत संप्रज्ञात योग इति आचार्य व्याख्यातम्। ईश्वर इष्टे इति ईश्वर सर्वं वदिष्यति ग्रंथ एव इदानीं वाचनीय। प्रणिधानात् भक्ति विशेषात् आवर्जितः ईश्वरः अनुगृह्णाति अभिध्यान मात्रेण। भक्ति विशेषात् भक्तिर्नाम भजनम श्रवणम कीर्तनम विष्णुरर्चनम पाद सेवनम इत्यादि नवधा भक्तिर्व्याख्याता अन्य शास्त्रेषु। अतएव भक्ति विशेष तत्र तेषु नहीं केवलम श्रवणे न केवलम मनने न पितु नायमात्मा प्रवचने न लभ्य न मेधया न बहुना श्रुते न जमे वै सवृणुते तेन लभ्य तस्यैष आत्मा वृणुते तनुष्वा। जो सर्वात्मना स्वात्मानं स्वकर्माणि वा स्वाचरितानि वा सर्वं परस्मै ब्रह्मणे समर्पयति जो माम स एव भक्तिमान मयि सन्न्यस्य कर्माणि इदानीं विस्मरामि। अच्छा चलो सर्वकर्माणि परित्यज्य मामेकं शरणं व्रज इत्यपि श्लोकान्तरं विद्यते। सर्वधर्मान् परित्यज्य अन्यत्र भगवान् वदति सर्वाण्येव कृतानि कर्माणि मदर्थमपि कर्माणि कुर्वन्नाप्नोति किल्बिषम् मयि एव कर्माणि सर्वाणि समर्पणीयानि अथवा किं समर्पणेन समर्पणेपि अहं त्वम् आगच्छति मम त्वं कर्मणि आगच्छति मम इदं कर्म इदं च मदीयं कर्म भगवदर्थम अहम अर्पयामि इत्यत्रापि कर्मसु मम त्वम् अस्त्येव। अतः मदर्थमपि कर्माणि न मम कर्माणि ईश्वरस्य इमानि कर्माणि इति कृत्वा यदा करोति पुरुषः तदा भक्ति विशेषो भवति। ईश्वरः भक्ति विशेषात् आवर्जितः आकृष्टः करुणाकरः ईश्वर आशुतोषः सदैव केवलं नामोच्चारण मात्रेण परितुष्टो भवति। आवर्जित अभिमुखीभूतः ईश्वरः शासनकर्ता जः अंतर्यामी परमेश्वरः सर्वेषु भूतेषु चेतनेषु अचेतनेषु च अवतिष्ठमानः पुरुषः जः पुरुष विशेषः स ईश्वरः उच्यते। शास्त्रेषु च अंतर्यामी शब्देन साक्षी शब्देन उच्यते। जब पृथिव्यां तिष्ठन् पृथिव्यांतरः पृथिवीं यं न वेद पृथिवीं जमयति एष ते अंतर्यामी अमृत इत्यादि शास्त्रेषु उपनिषत्सु व्याख्यातम्। तम एतादृशम् अनुध्यायिनम् ईश्वरः अभिध्यान मात्रेण अनुगृह्णाति अनुग्रहं करोति। अनुगृह्णाति अभिध्यान मात्रेण तदभिध्यानादपि योगिनः ईश्वराभिध्यानादपि अभिध्यानम् ईश्वराकाराकारी चित्तवृत्ति ईश्वराभिध्यानादपि योगिनः आसन्नतम समाधिलाभः फलं च भवति इति सूत्रं व्याख्यातम् व्यासभाष्ये। इदानीं तत्त्ववैशार्दी उच्यते। सूत्रांतरं पातयितुं विमृशति। सूत्रांतरम ईश्वर प्रणिधानादिति सूत्रांतरम अन्य सूत्रांतरम पातयितुम् अवतारयितुं विमृशति विचारयति। किं विचारयति? ईश्वर किम तस्मादेव आसन्नतम समाधि इत्यादि। नवा शब्दः ईश्वर न वा भवति अन्योपि कश्चित् उपायो न वा इति। नवा इति शब्दः किं विकल्पार्थकः निश्चयार्थकः संशयार्थको वा इति विचारयति। नवा शब्दः संशय निवर्तकः। नवा शब्दः संशय निवर्तकः। संशय निवर्तकः वा इति तु विकल्पार्थकः। तर्हि विकल्पेनापि संशयस्य निवृत्तिर्भवति। संशयो जातः। एतस्मात् योगात् योगज्ञानात् समाधे
अन्य कश्चिद उपायो अस्ति वा नास्ति वदति अस्ति ईश्वर प्रणिधानम उपाय अनेन च योगेन ईश्वर प्रणिधानेन च ईश्वर प्रणिधानेन वा यदा समाधिर्लाभो भवति तदा कश्चित अन्य संशयो नास्ति अन्य कश्चिद उपायो अस्ति वा नास्ति इति संशय निवर्तते यद्यवा शब्द विकल्पार्थक इति वार्तिके व्याख्या तर्हि तदादाय साधनम आदाय विकल्प साधनद्वयम् किं चित्तवृत्ति निरोधः ईश्वर प्रणिधानम वा अतः द्वे एव साधने द्वौ एव उपायौ समाधेः केवलं चित्तवृत्ति निरोधः ईश्वर प्रणिधानम वा इति अन्यः कश्चित् उपायो नास्ति इति संशय निवृत्तिः व्याचष्टे प्रणिधानाद वा इति प्रणिधानात् भक्ति विशेषात् मानसात् वा मानसात् काचित वाचिकात् कायिकात् वा आवर्जित अभिमुखीकृत तमनुगृह्णाति प्रणिधानात् प्रणिधानम नाम भक्ति विशेष भक्ति भेद सच भक्ति विशेष मानसो वा भवेत् वाचक स्मरणादिकम स्मरणम ध्यानम मानसिकम वाचिकाद वा वर्णनम कीर्तनम इति वाचिकम कायिकाद वा पूजनम अर्चनम इति कायिकम कायेन निष्पन्नम जत्तत् कायिकम वाचा निष्पन्नम वाचा निर्वृतम इति ठक वाचिकम कायिकम मानसिकम वा मानसम वा एतैः त्रिविधैः प्रणिधानैः अभिमुखीकृतः आवर्जित इत्यस्य अर्थ अभिमुखीकृतः तम एतादृशम अभिध्यायिनम भक्तम जो जुजुक्षुम पुरुषम ईश्वरः तम अनुगृह्णाति योगार्थे प्रवृत्तम पुरुषम समाध्यर्थम प्रवृत्तम पुरुषम केवला कैवल्याकांक्षिणम पुरुषं च अनुगृह्णाति अभिध्यानम किम अभिध्यानम अनागते अर्थे इच्छा अभिध्यानम किम अभिध्यान मात्रेण अभिध्यानम नाम इधर से उधर हो गया है तत्व अभिध्यानम अनागते अनागतार्थे इच्छा न आगत अनागत अप्राप्त प्रापणम इच्छा अप्राप्त प्रापणे या इच्छा तद अभिध्यान जद नाधिगतम भवति जद अधिगतम तदपि ध्यायेत पुरुष जद नाधिगतम तदपि ध्यायेत किंतु जद नाधिगतम तद नितराम ध्यायति कथम इदम लभ्यम स्यादिति कृत्वा तदे इच्छा पूर्विका ध्यानम जब तु अधिगतम तत्र इच्छा पूर्विका ध्यानम नास्ति रक्षणार्थम ध्यानम भवति किंतु जब अलब्धम तत्र अभिलाष पूर्विका इच्छा तावत् वर्तते तदेव अभिध्यानम इच्छा इदम अस्याभिमतम अस्तु इति तन्मात्र स्वरूपम वदति इदम अस्य अभिमतम अस्तु अभिध्यानम करोति इदम यत् किंचित भगवदर्थम दीयमानम वस्तु तद ध्यानम स्मरणम कीर्तनम पूजनम अर्चनम द्रव्यम यत् किंचित अस्ति कर्माणि वा सर्वाणि शुभानि वा कर्माणि पुण्यानि वा सर्वाणि अपुण्यानि तु न दातव्यानि स्वयमेव भोक्तव्यानि गच्छेत् सर्वकर्माणि परित्यज्य मामेकं सर्वकर्माणि अर्थात यानि पापमयानि कर्माणि तानि ईश्वरार्पितानि भवन्तु पुण्यानि कर्माणि अहं भुञ्जे तथा नास्ति शोभनं सर्वाणि कर्माणि भगवदर्थानि इति इदं दीयमानम् अस्य ईश्वरस्य अभिमतम् अस्तु इत्याकारिका या इच्छा सा इच्छा अभिध्यान पदेन उच्यते तन्मात्रेण न व्यापारांतरेण तन्मात्रेण मात्र पदस्य अर्थ व्यापारांतर से आवश्यकता नास्ति केवलम ईश्वराभिध्यान मात्रेण एव योगस्य सिद्धिर्जाता महता प्रयत्नेन समाधिर्लभ्यते चेतसां चित्तानां चित्तवृत्तीनां निरोधः महत् कठिनं वर्तते कः समर्थः सर्वासां चित्तवृत्तीनां निरोधः श्रुतमेव नैयायिकानां चित्तवृत्ति ज्ञानम अत्र सांख्ये उच्यते न्याय मते समवायन जज ज्ञानम
तदेव अत्र चित्तवृत्ति तत्र ज्ञानम, घट विषयकम ज्ञानम घटवृत्ति तत्र घट विषयकम ज्ञान। तरी न्याय मते योग सेत्सति वा न सेत्सति इति विचारः कर्तव्यः। तरी आचार्य उक्तम कि सर्वेषां ज्ञानानां यदा ध्वंसो भवति तदा भवितुं शक्नोति, किन्तु किञ्चिदत्र अस्ति अन्येषां ज्ञानानामपि उदयो भविष्यति विषय सान्निध्यात्। अतः मन्ये अहं चित्तवृत्ति निरोधो नाम ज्ञान निरोध किंचिदपि मम ज्ञानम न भवे तर्हि ज्ञानानां प्राग अभाव एव तत्र मंतव्य स्यात्। यतः विषय संपर्क स्यात् तर्हि तु ज्ञानं भविष्यति। तर्हि ज्ञानम उत्पाद्य तस्य ध्वंसापेक्षया ज्ञानमेव न करणीयं प्रक्षालनाधिकंकस्य दुरादस्पर्शनं वरम्। अथवा तन्मते योग प्रक्रिया सिद्ध्यत वा न सिद्ध्यत वा सर्वेषां दर्शनानां अन्यदेव साधनं मोक्षस्य अस्ति। मोक्षोऽपि तत्र भिन्नः, तत्साधनमपि भिन्नं, पदार्थानां विवेक एव साधनं। किन्तु इह तु योगः समाधि असंप्रज्ञात समाधि कैवल्य साधनम। तो यत्र अत्र सांख्य मते योग मते वेदांत मते च ज्ञानम नाम वृत्ति, वृत्तिर्नाम अंतःकरण से परिणाम। अंतःकरणम चित्तमिति आचार्य उत्तम बुद्धिरिति, बुद्धिरेव चित्तम। तत्तु चित्तम वेदांत मते एकमेव चतुर्धा व्यपदिश्यते। बुद्धि, मनः, अहंकारः, अभिमान। मनः, बुद्धि, चित्तम, अहंकार, मन बुद्धि चित्त अहंकार। चित्त मन बुद्धि चित्त मनो बुद्धि चित्तम अहंकार। यदा अहम इति भावना तदा अहंकार अभिमान जाए। यदा स्मरणं भवति तदा चित्तम इति तस्य अंतःकरण। चित्त अलग है, बुद्धि अलग, चित्त अलग नहीं, चित्त चित्त और बुद्धि अलग। वहाँ एक अंतःकरणं वदतु वा चित्तं वदतु मनो वदतु बुद्धिर्वदतु यदा वृत्तयः भिन्ना भिन्ना भवन्ति तदा इति आख्यादीयते। निश्चयात्मिका यदा निश्चयात्मकं ज्ञानं भवति तदा बुद्धिरिति व्यपदिश्यते। यदा संकल्प विकल्पात्मकं ज्ञानं तदा मनः इति उच्यते। एकमेव चित्तं चतुर्धा व्यपदिश्यते। यह सांख्य योगे च एकम चित्तम नास्ति, किंतु क्वचित् वार्तिके मया अवलोकितं कि एकमेव चित्तं चतुर्धा विभक्तम् इति अस्ति वार्तिकारः। वार्तिकारेण विज्ञान तन्मन्ये तथा नास्ति, तत्त्ववैशारद्यं तथा नास्ति। चित्तम अर्थात बुद्धि महतत्त्वम्। अहंकारः पृथक्, महतत्वात् अहंकार जाए। अहंकाराद मनस उत्पत्ति। त्रिविधम अंतःकरणम, त्रिविधम अंतःकरण सांख्यकारिका। बुद्धि पृथक तत्व, अहंकार पृथक तत्व, मन पृथक तत्व इति त्रिविधम त्रिस्वेव चित्तम इत्यर्थः। किंतु चित्तम अत्र शास्त्रे तत्तदाकार वृत्ति यदा भवति तच्चित्तम उच्यते। बुद्धेरेव वृत्ति। घट सन्निधानात् बुद्धि इंद्रिय प्रणालिकया अंतःकरणं निश्चित घटाकाराकारिता पटाकाराकारिता इति चित्तवृत्ति जाए। तादृशी ज्ञान प्रक्रिया अस्ति सांख्ये। तर्हि ईश्वराकाराकारित ज्ञात चित्तवृत्ति तदपि योगशास्त्रस्य उपायः इति उक्तम्। अग्रे चलतु। तन इदमस्याभिमतम् तन्मात्रेण न व्यापारांतरण इति शेषम सुगमम्। हाँ, अब चलिए सूत्रांतरम अवतारयितुं पृच्छत्। वार्तिकम विज्ञान भिक्षु आसीत् अर्वाचीन वाचस्पति मिश्रात्। अर्वाचीन वाचस्पति मिश्रा महान्तः विद्वांसः। तेषां पाण्डित्यस्य अन्तः सीमा नास्ति। ब्रह्मण सृष्टे सीमा अस्ति, किंतु वचन से किंचित सीमयु न। ते आचार्य वेदांतिनः वा द्वैतिनः वा नैयायिका वा अत्र तत्त्ववैशारदीं
लिखित्वा ते योगाचार्याः जाताः। एकं शास्त्रं यदा उत्थापयति व्याख्यातुं तदा स एव वर्तते, न तु नैयायिकः न तु वेदान्ती। एकत्र लिखितं सांख्य तत्व कौमुद्याम् इमे वेदान्ती न वदन्ति अंतःकरणावच्छिन्नं चैतन्यं जीव इति। तर्हि हस्तावच्छिन्नं चैतन्यम् अंगुल्यावच्छिन्नं चैतन्यं किं भविष्यति? तो खण्डयति। योगशास्त्रे च स्फोटं मण्डयति तत्त्ववैशारिक्याम् और धामत्यांच देवताधिकरणे स्फोटं खण्डयति। तर्हि किम अभिमतं तस्य? एकत्र स्फोटं खण्डयति, एकत्र स्फोटं मण्डयति। वर्णस्फोटं च व्याकरणे मण्डयति। अतः यदेव शास्त्रम् उत्थापयति तत्रैव परमाचार्यः जायते। न जाने कीदृशा आसीत् आचार्याणां चरणकपलेषु अस्माकं प्रणति सन्ततयः महान्तः आचार्याः। यदि भ्रामति न स्यात् तर्हि ब्रह्मसूत्रस्य आशयः प्रकटयितुं न शक्यते। यदि तत्त्ववैशारदी न स्यात् तर्हि व्यासभाष्यस्य आशयः कुतः प्रकटी भवेत्। तथैव सांख्यतत्त्वकौमुदी इति सांख्यकारिकायाः अभिप्रायः कथं प्रकटी भवेत् यदि वाचस्पति धन्योऽयं विद्वान्। तो वार्तिक विज्ञान भिक्षु इति ते तावत् विज्ञान भिक्षवः तत्त्ववैशारदीमेव अनुवदन्ति। किंचित किंचित वैशिष्ट्यं क्वचित क्वचित लिखति किंतु तस्मात् अतिरिक्तं किंचित न। एकम वैशिष्ट्यं वार्तिकस्य तत्त्ववैशारदीकारा अन्ये वाजे योगाचार्याः सन्ति ते मन्यन्ते पुरुषस्य प्रतिबिंबः बुद्धौ विशुद्धायां सप्तगुणान्वितायां बुद्धौ पुरुषस्य प्रतिबिंबो जायते। बिंब प्रतिबिंबे एव पुरुषः अभेदं मत्वा स्वात्मानं सुखिनं दुखिनं च मन्यते। वार्तिकारः वदति न तावत् बुद्धौ पुरुषस्य प्रतिबिंबः अपितु सुखाकाराकारिताया दुखाकाराकारिताया घटाकारिताया पटाकाराकारितायाः बुद्धे एव पुरुषे प्रतिबिंबः इति तेषाम् एकं वैशिष्ट्यम्। एतन्मतं च प्रायः व्यासभाष्येपि तत्त्ववैशारद्यामपि अर्वाचीना अपि ये विद्वांसः सन्ति ते खण्डयन्ति। अप्रतिसंक्रमः पुरुषः उच्यते तस्य संक्रमः क्वचित् नास्ति। तर्हि कथं पुरुषः दर्पणवद विद्यमानः यदि पुरुषः स्यात् तर्हि बुद्धिं स्वात्मानं प्रतिबिम्बयेत् तथा नास्ति। अपितु दर्पणे यथा पुरुषस्य प्रतिबिम्बो जायते देवदत्तस्य जगदत्तस्य तथैव दर्पणकल्पायां बुद्धौ समान्वितायां दमान्वितायां बुद्धौ किंवा निरुद्धायां बुद्धौ एकाग्रे वा बुद्धौ पुरुषस्यैव प्रतिबिम्बः। यदा निरुद्धे चेतसि निरुद्धे चित्ते पुरुषस्य प्रतिबिंबो जायते तदा पुरुषः मन्यते अहं समाधिस्थ इति। क्व समाधि? पुरुषः न बद्धः न मुक्तः। यथा एकाग्रे चेतसि तस्य प्रतिबिंबनं भवति तदा स मन्यते अहम एकाग्रीभूतः इति, एकाग्रो जातः। क्षिप्ते वा क्षिप्ते चेतसि मूढ़े चेतसि विक्षिप्ते चेतसि बुद्धौ महत्त्वे तस्य प्रतिबिंबो जायते तदा क्षिप्तोहमस्मि विक्षिप्तोहमस्मि मूढ़ोहमस्मि इति भावः जायते पुरुषः। पुरुषः न च क्षिप्तः न विक्षिप्तः पुष्कर पलाशवत् निर्लेपः इति गीयते। तथा यथा वेदान्तशास्त्रे एक एव पुरुषः वेदान्ते आसांख्ये च अनेके पुरुषा भवन्ति। तर्हि किमर्थम् अनेकत्वं पुरुषाणाम् अङ्गीकृतं साङ्ख्यशास्त्रे? एक एव पुरुषः कथं न? तर्हि एकस्मिन् मृते सति सर्वे एकस्मिन् म्रियमाणे सति सर्वे म्रियेरन् एकस्मिन् जाते सति सर्वे जायेरन् इत्यादि हेतवः तत्र उपाय। किन्तु एकात्मवादे तथा दोषो नास्ति।
यथा नास्ति तथा कदाचित प्रतिपादयिष्यते। इदानीं बहु आत्मवादे दोषः भोग सांकर्यम्। यदि बहवः आत्मानः व्यापकाः शिवदेवदत्तस्य जगदत्तस्य विष्णुमित्रस्य च सर्वे एव आत्मानं परस्परं संयुक्ता भवेयुः तर्हि देवदत्तेन कृतं यत् कर्म यच्च फलं तत्तु जगदात्मात्मनि अपि स्यात्। देवदत्तस्य शरीरेपि यथा देवदत्तस्य आत्मा अवच्छेद्यः तथैव जगदत्तस्यापि विष्णुमित्रस्यापि ईश्वरस्यापि परमेश्वरस्यापि इति एकस्य देवदत्तस्य भोगः सर्वेषामेव आत्मनां प्राप्येत। यदि अदृष्टं नियामकः स्यात् अदृष्टवशात् देवदत्तस्य कर्म देवदत्तात्मन एव भवेत् न तु जगदत्तात्मनि तर्हि अदृष्टमपि कुतः देवदत्तेन कृतम् अदृष्टमपि कुतः देवदत्तात्मन्येव समवायेन जन्येत न तु जगदत्तात्मनि। यदा देवदत्त शरीरं देवदत्त इंद्रियाणि देवदत्त मनश्च यथा स्वात्मना सह संयुक्तं तथैव अन्यात्मनापि सह संयुक्तम्। अतः एतत् सर्वं भोग सांकर्यं शांकर भाष्ये प्रतिपादितम्। वाचस्पति मिश्रेण तत्रैव भामत्यां व्युत्पादितम्। तस्मात् पुरुष बहुत्व से खंडनम तावत्। तथैव न्यायमतेपि अयमपि दोषः जे व्यापकात्मवादिनः सन्ति आत्मबहुत्ववादिनः तेषां मते दोष। जे वैष्णवाः आत्मा अणु सूक्ष्म तेषां मते दोषो नास्ति। जे च मध्यम परिमाणवादिनः जैनः तेषां मतेपि दोषो नास्ति। अतः भवेत् नाम यस् विवाह तस्य गीतिका गीयते इदानीं योगशास्त्रं गृहीतम् अतः योगशास्त्रस्य चर्चा कर्तव्या। भाई तो भारती के 2 लाइन आरम्भ कर दें। नहीं लंबा। अच्छा ठीक, कल करिएगा बात। ठीक।